केचन मित्राणि विद्यालयस्य ग्रीष्मावकाशे पुण्यक्षेत्रदर्शनाय देवभूमिम् उत्तराखण्डम् अगच्छन्। तदानीं वर्षारम्भकालः आसीत्। सर्वे अपि गौरीकुण्डनामकं स्थानं प्राप्तवन्तः। यदा ते श्रीकेदारक्षेत्रम् आरोहन्तः आसन् तदा लक्ष्यप्राप्तेः पूर्वं वेगेन वृष्टिः आरब्धा। सहसा सर्वत्र अन्धकारः प्रसृतः। नद्याः तीव्रजलवेगेन सेतुः भग्नः। पर्वतस्खलनं सञ्जातम्। सर्वे अपि उच्चस्वरेण अक्रन्दन्, ईश्वरं प्रार्थयन्तः च, हे भगवन् रक्ष अस्मान् रक्ष इति। सर्वेषाम् अधैर्यं दृष्ट्वा नायकः सुधीरः सर्वान् सान्त्वयन् प्रेरयन् च अवदत्, अयि भो मित्राणि, अस्मिन् विपत्काले वयं धैर्यम् अवलम्ब्य कमपि उपायं चिन्तयामः। अरे भ्राता, किं वदसि? अस्माकं मृत्युः एव सन्निकटे अस्ति। एवं चेत् कथम् उपायः चिन्तनीयः? मित्र, विषादं मा कुरु। यदा वृष्टिः शान्ता वातावरणं च स्वच्छं भविष्यति तदा वयं सम्भूय सेतुं मार्गं च निर्माय पुनः स्वलक्ष्यं प्रति गमिष्यामः। एतस्यां स्थितौ वयं किमेतद् अत्यन्तं दुस्साध्यम् असम्भवं च कार्यं कर्तुं शक्नुमः? प्रियमित्राणि, वयम् आत्मविश्वासबलेन इदम् असम्भवमपि कार्यं सम्भूय अवश्यं साधयितुं शक्नुमः। तेन अस्माकं लक्ष्यप्राप्तिः प्राणरक्षा चापि भविष्यति। किमिदं सम्भवति? नूनं सम्भवति मित्र। अस्मिन् प्रसङ्गे अहं हितोपदेशस्य एकां कथां श्रावयामि। का कथा? वद मित्र, वद। सावधानं शृण्वन्तु। अस्ति गोदावरीतीरे एको विशालः शाल्मलीतरुः। तत्र प्रतिदिनं दूरदेशात् पक्षिणः आगत्य निवसन्ति स्म। अध कदाचित् तत्र कश्चित् व्याधस्तण्डुलकणान् विकीर्य जालं विस्तीर्य च प्रच्छन्नो भूत्वा स्थितः। तस्मिन्नेव काले चित्रग्रीवनामा कपोतराजः सपरिवारः आकाशमार्गे गच्छति स्म। केचन कपोताः वनमध्ये तण्डुलकणान् अवलोक्य लोभाकृष्टाः अभवन्। ततो चित्रग्रीवः तण्डुलकणलुब्धान् कपोतान् अवदत्, कुतोऽत्र निर्जने वने तण्डुलकणानां सम्भवः? तद् निरूपयताम्। कश्चित् व्याधो अत्र भवेत्। सर्वदा अविचारितं कर्म न कर्तव्यम्। एतद्वचनं श्रुत्वा कश्चित् कपोतः सदर्पमवदत्, आहा, किमर्थमेवमुच्यते? वृद्धानां वचनं ग्राह्यमापत्काले ह्युपस्थिते। सर्वत्रैवं विचारे तु भोजने अपि अप्रवर्तनम्। तस्य वचनं श्रुत्वा चित्रग्रीवस्य च अवज्ञां कृत्वा सर्वे कपोताः भूमौ अवतीर्य तण्डुलकणान् भोक्तुं प्रवृत्ताः। अनन्तरं ते सर्वे तेन जालेन बद्धाः अभवन्। ततो यस्य वचनात् कपोतास्तत्र बद्धास्तं सर्वे तिरस्कुर्वन्ति स्म। इदं दृष्ट्वा चित्रग्रीवः अवदत्, अयम् अस्य दोषो न। अनागतविपत्तिं को वा ज्ञातुं समर्थः? अतो अस्मिन् विपत्काले अस्माभिः अस्य तिरस्कारम् अकृत्वा कश्चन उपायश्चिन्तनीयः। यतो हि विपत्काले विस्मयः एव कापुरुषलक्षणं। सत्पुरुषाणां लक्षणं तु विपदि धैर्यम्, अध अभ्युदये क्षमा, सदसि वाक्पटुता, युधि विक्रमः, यशसि च अभिरुचिर्व्यसनं श्रुतौ,
प्रकृतिसिद्धमिदं हि महात्मनाम्। अतो अधुना अस्माभिः धैर्यमवलम्ब्य प्रतीकारश्चिन्त्यताम्। प्रियमित्राणि, लघूनामपि वस्तूनां संहतिः कार्यसाधिका भवति इति नीतिवचनं लोकसिद्धम्। अतः अस्माभिः सर्वैः एकचित्तीभूय जालमादाय उड्डीयताम्। एवं विचार्य सर्वे पक्षिणः जालमादाय उत्पतिताः। अनन्तरं व्याधः सुदूरात् जालापहारकान् तान् अवलोक्य पश्चात् अधावत्। परं तस्य दृष्टिपथात् दूरं गतेषु पक्षिषु स व्याधो निवृत्तः। अध व्याधं निवृत्तं दृष्ट्वा कपोताः उक्तवन्तः, स्वामिन्, किमिदानीं कर्तुमुचितं? चित्रग्रीव उवाच, प्रियकपोताः, अस्माकं मित्रं हिरण्यको नाम मूषकराजः गण्डकीतीरे चित्रवने निवसति। सो अस्माकं पाशान् दन्तबलेन छेत्स्यति। एतत् आलोच्य सर्वे हिरण्यकस्य विवरसमीपं गताः। हिरण्यकश्च सर्वदा अनिष्टशङ्कया शतद्वारं विवरं कृत्वा निवसति। ततो हिरण्यकः कपोतानाम् अवपादभयात् चकितस्तूष्णीं स्थितः। चित्रग्रीव उवाच, सखे हिरण्यका, किम् अस्माभिः सह न सम्भाषसे? ततो हिरण्यकस्तद्वचनं प्रत्यभिज्ञाय आनन्देन त्वरया बहिः निस्सृत्य अब्रवीत्, आहा, पुण्यवान् अस्मि, मम प्रियसुहृत् चित्रग्रीवः समायातः। पाशबद्धान् कपोतान् दृष्ट्वा स विस्मयं क्षणं स्थित्वा अवदत्, सखे, किमेतत्? चित्रग्रीवो अवदत्, सखे, एतद् अस्माकं विचारहीनतायाः फलम्। तच्छ्रुत्वा हिरण्यकः चित्रग्रीवस्य बन्धनं छेत्तुं सत्वरम् उपसर्पति। तदा चित्रग्रीवो अवदत्, मित्रा, मा एवं, पूर्वं मदाश्रितानाम् एतेषां पाशान् छिनत्तु, पश्चात् मम। एतदाकर्ण्य हिरण्यकः प्रहृष्टमनाः पुलकितः सन् अब्रवीत्, साधु मित्रा, साधु, अनेन आश्रितवात्सल्येन त्वं त्रैलोक्यस्यापि स्वामित्वं प्राप्तुं योग्योऽसि। ततो हिरण्यकः स्वमित्रैः सह सर्वेषां कपोतानां बन्धनानि छिनत्ति स्म। सर्वे कपोताः पाशविमुक्ताः अभवन्। सहर्षं पुनः उड्डीय आकाशमार्गेण गच्छन्तः सर्वे कपोताः राजानं चित्रग्रीवं प्रशंसन्ति। भवतः नीतिशिक्षया नायकधर्मेण च वयं सर्वे सुरक्षिताः, धन्याः वयं। कथां श्रावयित्वा नायकः सर्वान् सम्बोधयति, मित्राणि, आपद्ग्रस्ताः कपोताः बुद्धिबलेन सङ्घटनसामर्थ्येन च आत्मसंरक्षणं कृतवन्तः। तर्हि किमर्थं वयं सङ्घटिताः भूत्वा आत्मसंरक्षणं कर्तुं न शक्नुमः? नायकस्य प्रेरकवचनैः उत्साहिताः सर्वे अपि भयं, शोकं, सन्देहं च विहाय सेतुनिर्माणकार्ये संलग्नाः जाताः। भगीरथप्रयत्नैः सेतुनिर्माणं कृत्वा तैः स्वीयप्राणाः, अन्येषां च प्राणाः संरक्षिताः।